सर्वसंपदाय सकल संपदाय सकलांतुरमंजज्ञानगुणाध्यक्षाय नमः गुंडी కదా చాలవా కవరు తీసుకోపోలే गोविंदाय नमः विष्णवे नमः मरुदोनाय नमः त्रिविक्रमाय नमः वामनाय नमः त्रिनेत्राय नमः ऋतिकेताय नमः पद्मनाभाय नमः दामोदराय नमः कुंकुमकं నువ్వు అట్రా నువ్వు పక్కకు వస్తే వాళ్ళంతా ओम अद्य पूर्वोत्सर्जंगणविदेशनविचिट्टा श्रीमान् श्रीमतः श्रीजमानस्य गोत्रोद्भवस्य गोत्रोद्भवस्य रवीन्द्रनाथ नामधेयस्य अरुणा नाम्याः नरेन्द्र रामानुज नामधेयस्य नवेतेजा नाम्याः नितिन महावीर नामधेयस्य सकुटुम्बस्य आर्किल गोत्रोद्भवस्य विजयभास्कर नामधेयस्य रम्यता नाम्याः हितेश नामधेयस्य प्रणव साकेत नामधेयस्य सकुटुम्बस्य कुम्बालगोत्रोद्भवस्य विजयम्म नाम्याः जगन्मोहन नामधेयस्य भारती नाम्याः हर्षवर्ष नामधेयस्य सह कुटुम्बानां पर्यावृद्ध्यर्थं धर्मार्थकामोक्षार्थम इष्टकाम्यार्थमनोवाञ्छामनोरथफलसिद्ध्यर्थं श्री लक्ष्मी वेंकटेश्वरी स्वामी देवता पूजनं करिष्ये गणानान्त्वा गणपति गुम्मवामहे कविं कवीनामुपवस्त्रवत्तमं ज्येष्ठराजन् ब्रह्मणान् ब्रह्मणस्पद आनन्दरुन्मन्नोतभिच्चेदसादनं कल्याणाद्भुतगात्राय कामिनार्थप्रदायिने श्रीवैकुण्ठनिवासाय श्रीनिवासाय मंगलम ओम ध्यायामि हरिद्रासनं कुमारं समर्पयामि विधार्थं हरिद्रासनं कुमारं समर्पयामि अल पुष्पैः पूजयामि ओम सुधाय नमः वसुधारिण्ये नमः सर्वमंगलाकारिण्ये नमः सर्वमंगलरूपिण्ये नमः सर्वैश्वर्यप्रदायकाय नमः सकलज्ञानसम्पन्ने नमः नानाविध दिव्य परिमल पत्र पुष्प अक्षरान् समर्पयामि अमृतान् देवामृतं प्राणाधनाच वनाच ब्रह्मणे स्वाहा महाकाली लक्ष्मी दर्ध्योदात्स्वरूपिणी हिरण्यवात्रमदो भूर्णं नरारे मधुयोधानेरे एकदा ब्राह्मणमुपहारते साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं वारमेत्युं रालते सन्ततं तन्मङ्गलानि भवन्तु नित्यं श्रीरस्तु नित्यमङ्गलानि भवन्तु श्री लक्ष्मी वेंकटेश्वरी माता की తీర్థం తీసుకోనా చటారా ఎన్ని తీర్థం ప్రసాదం అన్ని అక్కడ ఇస్తా ఒక 10-15 గోదండ దేప ఇక్కడ సైడ్ రండి అటనే కవర్ నా తీసుకుంది చైతన్య అక్కడ కవర్లో కాలువలు పెట్టింది ఆడ కవర్లు కదా అమ్మవారి కాడ పెట్టింటి మీ ఎవరు కదిలిచ్చారు అక్కడ ఉండేది మా నాయన ఆడ ఉండడు అది కాదు కవర్ ఉండాలి మాడా पुत्रोदमाने पौत्रोदमाने पुत्र पौत्र वृद्धमार्वर्धम दाम यजमानपर्यावृद्धिरस्तु व्यापारावृद्धिरस्तु उद्योगावृद्धिरस्तु इष्टकाम्यार्थ मनोरथफलसिद्धिरस्तु यजमानस्याः राजकीय उन्नत उद्योग प्राप्ति द्वारा सर्वाभीष्टफलसिद्धिरस्तु तथास्तु
यतमानं भवति जरायुः पुरुषत्वरे ब्रह्मणो वेदामृतेन वृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च